नमस्कारः ई पाठशालायाम् अस्याम् भवतः स्वागतम्। इदानीं दशमं पत्रम् अर्वाचीनं ज्योतिर्विज्ञानम् इति विषये भवान् पठति। तत्र त्रयोदशः पाठः बुधस्वरूपम्। अस्य पाठस्य पठनेन भवतः का उपलब्धिः भविष्यति इति विषये किञ्चित् चिन्तनम्। बुधस्वरूपम् इति पाठस्य पठनेन भवान् बुधग्रहस्य विषये, तस्य स्वरूपविषये ज्ञानं कर्तुं शक्ष्यति। बुधस्वरूपज्ञाने नैपुण्यम् आगमिष्यति। बुधग्रहस्य बिम्बात्मकं स्वरूपं कीदृशं, कलात्मकमानं च कीदृशम् इति तयोः आनयने भवान् दक्षो भविष्यति। बुधस्य पृष्ठे वायुमण्डलीयतत्त्वानां ज्ञाने सक्षमो भविष्यति। बुधस्य पृष्ठे तापक्रमस्य ज्ञानं केन प्रकारेण करणीयम् इति विषये सारल्येन ज्ञातुं शक्ष्यति। बुधे संक्रमणस्य ज्ञाने दक्षो भविष्यति। अस्य परिचयः। अपरिमितगगनमण्डले असंख्यरजःकणाः विराजमानाः सन्ति। तेषु असंख्यरजःकणेषु केचन अमृतरश्मयः, केचन विष इव रश्मयः पृथिव्युपरि अन्यतारायामुपरि च पतन्ति। असंख्यरजःकणेषु केचन कणाः पिण्डानि वा काले काले विलुप्ताः जाताः, एवञ्च कानिचन पिण्डानि सनातनत्वेन सहजं शाश्वतं वर्तन्ते। शाश्वतविराजमानेषु पिण्डेषु कानिचन पिण्डानि शाश्वतम् एकस्थाने एव स्थिताः सन्ति, तेषां परिवर्तनं नैव जायते। अस्मादेव कारणात् तेषां संज्ञा नक्षत्रम् इति ज्योतिर्विद्भिः कृतम्। एवञ्च तासामाधारेण ग्रहगणना अयनांशादिविचारः क्रियते स्म। यथा केतकीग्रहगणिते आचार्यवेङ्कटेशनचित्रायाः सनातनत्वात् अयनांशसाधनविधिः वर्णितः। चित्रा सदा तिष्ठति रोचनामा सनातनत्वं सहजं तु तस्मात् चित्रा सकाशादयनांशसिद्ध्यम् इति। तस्य संज्ञा ग्रह इति शास्त्रेषु प्राप्यते। अत एव ग्रहाणां संख्या सप्त वर्तते। द्वौ छायाग्रहौ राहुकेतु इति आहत्य ग्रहाः नवसंख्याकाः भवन्ति। वेदेषु कर्मकाण्डेषु लोकव्यवहारे च ग्रहाणां संख्या, राशीनामधिपतयः, जपसंख्या, तेषां क्षेमोपायः, यन्त्रमन्त्रौषधीनां चर्चा बृहद्रूपेण प्राप्यते। नवग्रहेषु द्वौ मुख्यग्रहौ सूर्यचन्द्रौ, पञ्चताराग्रहाः भौम, बुध, गुरु, शुक्र, शनयः, द्वौ छायाग्रहौ राहुकेतूश्च। नवग्रहेषु मध्ये बुधग्रहस्य स्वकीयसत्ता, सूर्य इव सूर्यस्यानुचरत्वे न वा दृश्यते। सूर्यस्य सर्वाधिकं समीपे बुधः वर्तते। एतस्यापि ज्ञानं प्राचीनकाले सम्यगासीत्। अत एव बुधग्रहस्य स्वरूपादिविचारः अत्यन्तमहत्त्वपूर्णं वर्तते। भारतीयज्योतिषशास्त्रानुसारं चन्द्रस्यात्मजः बुधः पञ्चताराग्रहेषु एको ग्रहोऽस्ति, यः भूकेन्द्रिकगणनायां भूमेरुपरि तृतीयकक्षायां स्वकीयस्थितिवशात् वृत्ताकारे पथि भ्रमति। एवञ्च दीर्घवृत्तीयकक्षायां सूर्यकेन्द्रिकगणनायां सूर्यस्योपरि प्रथमकक्षायां स्वकीयस्थितिवशात् सूर्याकर्षत्वात् दीर्घवृत्तीयपथे परिभ्रमणं करोति सनातनकालात् इयं परम्परा प्रचलिता वर्तते। संस्कृतवाङ्मये अस्य बुधस्य शशिजः, तारापुत्रः, चन्द्रजः, सोमपुत्रः, ज्ञः, बोधनः, विबुधः, कुमारः, सौम्यः, रोहिणेयः, राजपुत्रः इति अनेके पर्यायवाचकाः सन्ति। एतदतिरिक्तं लोके नामान्तरमपि प्राप्यते, यथोक्तं दैवज्ञाभरणे। बुधश्चन्द्रसुतोऽथज्ञो विबुधो बोधनस्तथा, कुमारो राजपुत्रश्च तारापुत्रस्तथैव च। अमरकोशेऽपि
रौहिणेयौ बुधस्सौम्यः समौ शौरिर्शनैश्चरौ इत्यादीनि नामानि प्राप्यन्ते। विष्णुपुराणे बुधस्य उत्पत्ति विषये एका कथा प्राप्यते। बृहस्पतेः पाणिगृहीतायाः भार्यायाः गर्भे चन्द्रात् बुधः जातः। एवञ्चार्षपरम्परायां सूर्यसिद्धान्तादिषु ब्रह्मणः सकाशात् पञ्चभूतानामुत्पत्तेः पश्चात् पृथ्वीतत्त्वतः बुधस्योत्पत्तिर्भवति। ग्रहादीनां साधनक्रमे क्रान्तिवृत्तात् षष्ठीकलात्मकं परमशरान्तरं स्वकीयायां कक्षायां परिभ्रमति। मन्दफलशीघ्रफलसंस्काराभ्यां संस्कृतः बुधग्रहस्तु स्पष्टं जायते। तथा च अस्य मध्यमा गतिः एकोनषष्टिः कला अष्टौ विकला सूर्यतुल्यैव वर्तते। बुधबिम्बोपरि वायुमण्डलं वर्तते। सूर्यस्यात्यधिकसामीप्यत्वात् सूर्यरश्मयः बहुलतया परावर्तन्ते। अत एव बुध अत्युज्ज्वलः शून्यकोटिकनक्षत्रमिव दृश्यते। अत ज्योतिर्विद्भिः दिवापि सूर्यकिरणान् यन्त्रविशेषेण प्रतिरोध्य दूरदर्शकयन्त्रेण विलोक्यतेयं। परन्तु सर्वदा सर्वत्र दर्शनं नैव जायते। बुधमण्डले कानिचन धूमिलचिह्नानि दृश्यन्ते। येषाम् अपरिवर्तनत्वात् चन्द्रमा इव बुधस्य अक्षभ्रमणकालः परिभ्रमणकालसमो सिध्यति। बुधे सर्वाधिकः तापः सञ्जायते। तस्य इमानि पारिभाषिकपदानि सावधानेन पठनीयानि। सर्वप्रथमं सौम्यः। सोमेन अर्थात् चन्द्रेण उत्पन्नः सौम्यः बुधः, अतः सौम्यः इति कथ्यते। द्वितीयं शरं। क्रान्तिवृत्तात् ग्रहाणां सौम्ययाम्यान्तरं नाम शरः। स तु मध्यमस्पष्टभेदात् द्विविधः। संक्रमणं। बुधसूर्ययोः कक्षयोर्मध्ये क्रान्तिसंपाते वा यदि भूः तिष्ठति तदा संक्रमणं जायते। एतत् अधोलिखितं वृत्तचित्रं भवता सावधानेन पठितव्यम्। अनेन अस्य स्पष्टता भवति। अग्रे च बुधः सूर्यस्य समीपतमो ग्रहो बुधः पुरातनकालात् परिचित आसीत् ज्योतिर्विदाम्। कक्षावृत्तं चास्य लघुतमं दैनिकगतिश्चात एव सर्वाधिका ग्रहाणां। परिमाणविषये मुख्यग्रहाणामयं लघुतमः परन्तु उत्केन्द्रितास्य पर्याप्ता द्विमिता। अस्यैव अक्षभ्रमणकालो भगणकालसमः। आधुनिकचित्रदर्शनं। सूर्यस्य अतिसमीपवर्तित्वात् सूर्यरश्मयो बहुलतया परावर्तन्ते। ग्रहश्च अत्युज्ज्वलः शून्यकोटिकनक्षत्रमिव प्रकाशते। ज्योतिर्विद्भिर्दिवापि सूर्यकिरणान् यन्त्रविशेषेण प्रतिरोध्य दूरदर्शकयन्त्रेण अयं दृश्यते। परन्तु सर्वत्रास्य दर्शनं न सुलभम्। प्रसिद्धज्योतिर्विद् कापर्निकस् महोदयः अस्य दर्शनेच्छया सः पञ्चत्वं गतः। यतस्तस्य निवासस्थाने क्षितिजं प्रातःकाले सन्ध्याकाले वा सदैव कुज्झटिकापूर्णमेवासीत्। अयं ग्रहो यदा कदा दृश्यते? दर्शनमपि अल्पकालिकमेव। यतः सूर्यसामीप्यात् आकाशे सूर्यसमीपमेवास्य दर्शनं सम्भवम्। तच्च सूर्यकिरणौज्ज्वल्यात् दुष्करम्। अस्य सूर्यात् कोणीयान्तरम् 18 अंशाधिकम्, 28 अंशाल्पम्। अत एव सूर्योदयात् किञ्चित् पूर्वमुदेति, सूर्यास्तात् किञ्चित् पश्चादस्तमेति। सूर्योदये कतिपयदिवसानि पश्चात् परमेणान्तरकाले सूर्यास्ते कतिपयदिवसानि पूर्वं परमेणान्तरकाले च दृश्यते अयम्। युतिकालस्य 1-1-0
మిత దివసత్వాత్ వర్షే త్రీణి చ పూర్వ పరమేణాంతరాణి సంభవాని. పరంతు సర్వేషు పరమేణాంతరేషు న సర్వోచిత ప్రేక్షణీయత. క్రాంతివృత్తం వసంత ఋతౌ క్షితిజస్య సమీపతమం శరది క్షితిజా దూరతమం అత ఏవ వసంత ఋతౌ పూర్వం పరమేణాంతరే పశ్చిమ దిశాయాం సూర్యాస్తకాలే శరదర్తౌ పరం పరమేణాంతరే పూర్వదిశాయాం సూర్యోదయకాలే హియస్య బుధస్య దర్శనం అనుకూలతమం సులభతమంచ. ఏక నవ పంచ షట్ క్రిస్తాబ్దే సూర్యాధికానుకూల ప్రేక్షణీయత. ఫర్వరి మాసస్య ఏకవింశతితమే దినాంకే డిసెంబర్ మాసస్య పంచవింశతితమే దినాంకే చ భవతి స్మ. తదా కోటిక నక్షత్రమివా భాతి. అస్య గ్రహస్య బుధస్య పరిక్రమణం. బుధః సూర్యం పరితః 88 దినేషు 0.24085 వర్షభాగే పరిభ్రమతి. అర్థాత్ అస్య పరిభ్రమణకాలః 88 దినాని. దీర్ఘవృత్తాకార కక్షాయా మధ్యమకర్ణః 3 0 0 0 0 0 0 క్రోషార్ధాని. సూర్యోదయస్య దూరత్వం అల్పతమం 2 8 5 5 0 0 0 0 క్రోషార్ధం. దీర్ఘతమ దూరత్వం చ 4 3 3 5 0 0 0 0 క్రోషార్ధమితం. దీర్ఘవృత్తస్యోత్కేంద్రిత 0.2 0 6 మితా. కక్షాయా వేగః 23 క్రోషార్ధాత్మకం ప్రతి సెకండం అస్తి. నీచైః వేగః 36 క్రోషార్ధాత్మకం ప్రతి సెకండం భవతి. దృశ్యబింబవ్యాసస్య దీర్ఘతమం మానం 13 మితం, అల్పతమం మానం 5 మితమస్తి. మధ్యమామానం చ 6.68 వికలామితం అస్తి. వాస్తవిక వ్యాసశ్చ గణనయా 3 1 9 0 క్రోషార్ధమితం ఆగచ్చతి. అస్య బుధస్య దృష్టి కళాశ్చ. యుతికాలః 1 1 6 దినాని లభ్యతే. లఘుయుతే 22 దినాని పూర్వే పశ్చాద్వా పరమేణాంతరం భవతి. పరమేణాంతరస్య 33 దినాని పూర్వే పశ్చాద్వా ప్రధానయుతిర్దృశ్యతే. ప్రధానయుతౌ పూర్ణాః కళాః లభ్యంతే. పరమేణాంతరయోః 8వీ కళా లఘుయుతావమా వర్తతే. యథా యథా బుధః సూర్యం పరితో భ్రమతి తథా తథా చంద్రకళా ఇవ కళాః ప్రాప్నోతి. యదాయం ప్రధానయుతౌ తదా కళాస్తు పూర్ణాః. పరంతు దూరత్వం పరమేణాంతరాపేక్షయా అత్యధికం. అత ఏవ భాస్వరత్వం పరమేణాంతరాపేక్షయా నాధికం. అత ఏవ భాస్వరత్వం గ్రహస్య కళానాం న్యూనాధికమాత్రయా నాధీనం. ఇదానీం బుధస్య అక్షభ్రమణం. బుధమండలే కానిచన ధూమిల చిహ్నాని దృశ్యతాం యాంతి. ఏషాం అపరివర్తనశీలత్వాత్ చంద్రస్యేవ బుధస్యాపి అక్షభ్రమణకాలః పరిక్రమణకాలసమ ఇతి సిద్ధ్యతి. అస్య తథ్యస్య ప్రమాణమచిరాత్ పూర్వం మౌంట్ విల్సన్ వేదశాలాయాముపలబ్ధం. అస్తి ఏకం సూక్ష్మతామాపకయంత్రం థర్మోకపల్ యంత్రం. తద్వారా ఇమాహ ఇతత్వా మానం ఆగచ్చతి. అతః అనేన మానేన బుధయుతికాలః 1.16 దినాని ఇతి సిద్ధ్యతే. యేన నక్షత్రాణాం అత్యల్ప మాత్రకతాపి మాప్యతే చంద్రస్య గ్రహాణాం చ అప్రకాశిత భాగానామపి తాపో మాప్యతే. అనేన సూర్యాప్రకాశిత భాగః కించిన్మాత్రమపి తాపవికిరణం నకరోతి.
यदि कदाचिदपि तेन सूर्यप्रकाशकिरणाः लब्धाः तर्हि किञ्चिन्मात्रं तापविकरणम् अवश्यं भवेत्। उत्केन्द्रितायाः पर्याप्तत्वात् दृश्यताभेदा अस्य चन्द्रापेक्षया महीयांसः। रेखांशदृश्यताभेदात् रेखांशेषु केवलं 30% वर्तते। इदानीं बुधस्य तापक्रमः रेडियोमेट्रिक परीक्षणैः अर्थात् सूक्ष्मतामापकयन्त्रैः बुधस्य तापो माउंट विल्सन वेधशालायां मापितः। बुधस्य भागेषु मध्याह्नकालीन तापक्रमः 4.4 डिग्री सेंटीग्रेड मितः। तत्र सूर्यकिरणेषु सीसमपि द्रवी भविष्यति। अप्रकाशित भागस्य तापक्रमः प्रायेण 2-7-3 डिग्री सेंटीग्रेड मितः। तापक्रमस्य एतावदाधिक्यं सूर्यसमीप्याद् वातावरणाभावाच्च अस्ति। बुधस्य वायुमण्डलम्। बुधे वायुमण्डलं न विद्यते। बुधस्य पिण्डमात्रा पृथिव्याः पिण्डमात्रायाः भागमिता। गुरुत्वाकर्षणञ्च पार्थिवगुरुत्वाकर्षणस्य 0.34 भागमितम्। इदं स्वल्पं गुरुत्वाकर्षणं वायुमण्डलस्य वाष्पाणां वाष्पशून्यम् अर्थात् बुधं वायुमण्डलविहीनं करोति। वायुमण्डलरक्षणे ग्रहस्य उपग्रहस्य वा सामर्थ्ये तत्पृष्ठस्थ विमोचन वेगोपेक्षि। भूमि विमोचन वेगः 7 क्रोशार्धात्मकः प्रति सेकेण्डमितम् अस्ति। अर्थात् यदि किमपि वस्तु अस्मात् विमोचन वेगात् प्रक्षिप्यते तर्हि गुरुत्वाकर्षण रज्जुं भित्वा तद् महाकाशं गच्छति। चन्द्रपृष्ठे विमोचन वेगः क्रोशार्धात्मकः प्रति सेकेण्डम् अस्ति। अत एव तत्र वायूनां व्यूहाणवो झटिति महाकाशे व्यलीयन्ते। वायुमण्डलस्य वायुव्यूहाणां महाकाशे वेगः विलीनत्वं निष्पक्षिमपेक्षते प्रति सेकेण्डं हैड्रोजनस्य वेगः 1.014 क्रोशार्धात्मकः। नाइट्रोजनस्य 0.30 क्रोशार्धात्मकः। ऑक्सीजनस्य 0.28 क्रोशार्धभागः। कार्बन डाइऑक्साइडस्य च 0.24 क्रोशार्धभागोस्ति। विज्ञानविदां मतमिदं यत् यदि विमोचन वेगः त्रिगुणितः तर्हि कतिपयैः सप्ताहैः यदि विमोचन वेगः चतुर्गुणितः तर्हि कतिपय वर्ष सहस्रैः यदि विमोचन वेगः पञ्चगुणितः तर्हि कतिपय वर्ष कोटिभिः वायुमण्डलस्य वायवो महाकाशे विलीना भविष्यन्ति। बुधस्य परिक्षेपणस्य 7 मितो मानांकोपि वायुमण्डल भावं स्थापयति। सूर्ये बुध संक्रमणमपि प्रदर्शयति उज्ज्वल वलय दर्शनत्वात् वायुमण्डलाभावत्वम्। रश्मिविश्लेषकयन्त्रेण गृहीते बुधस्य वर्णच्छत्रं सूर्यस्य वर्णच्छत्रं च सर्वथा सममेव। अर्थात् बुधे नास्ति किमपि वायुमण्डलम्। यस्माद् भेदनेन बुध परावर्तित सूर्यकिरणानां वर्णच्छत्रे कोऽपि भेदः स्यात्। एवं बुधस्य वायुमण्डल विहीनत्वं सुसिद्धं वर्तते। इदानीं बुधचन्द्रयोः का समानता इति विषये किञ्चित् पठामः। बुधचन्द्रयोः पर्याप्ता समानता विद्यते। उभयत्र स्वल्पपरिक्षेपणशक्तिरस्ति। उभयत्रापि अक्षभ्रमणकालः परिक्रमणकालसमत्वं वर्तते। उभयत्र च वायुमण्डलाभावः। एवं प्रतीयते यत् बुधोऽपि चन्द्र इव बहुलतया पर्वतपूर्णः। तयोः व्यासमानस्य पिण्डमात्राया गुरुत्वाकर्षणस्य च समत्वं लभ्यते। इदानीं बुधनीचस्य च्युतिः
बुधकक्षाया बृहदक्षः प्रतिशतकं पञ्चसप्त शून्य विकलागत्य पूर्वदिशां विचलति। विचलनमिदं कदाचित् शुक्रादीनां विक्षेपशक्तिभिर्जायते। लेवेरिये महोदयेन एक अष्ट चतुर पंच तमे ख्रिस्ताब्दे उपलब्धं यद् नीच बिंदु गणितागता स्थितिर्वेद प्राप्त स्थित्या अग्रवर्तिनी अतस्तेनानुमिता सूर्यबुधांतरालं कस्यचन अपि अलक्षितग्रहस्योपस्थितिः। परन्तु सूक्ष्मतया वेधेन एनापि तत्र तद्दर्शनं नोपलब्धम्। अस्य च्युतिः रहस्यपूर्णैवासीत् यावत् अचिरात् पूर्वम् आइन्स्टाइन् महोदयेन सापेक्षवादेनापि अस्याः सुष्ठु कारणं व्याख्यातम्। अधः तद्विज्ञानार्थम् एतत् चित्रं द्रष्टव्यम्। इदानीं बुधस्य संक्रमणानि। साधारणतो लघुग्रहौ बुधशुक्रौ लघुयुतौ सूर्यस्य किञ्चित् उपर्यधो वा कक्षायां भ्रमतः। कक्षाणमनत्वात् परन्तु यदि पृथिवी तयोः क्रांतिसंपाते तिष्ठति तर्हि तौ संक्रमणं कुर्वन्तौ दृश्येते। अर्थात् सूर्यबिम्बे तौ बिन्दुरूपेण गच्छन्तावलोक्येते। इदं चन्द्रकृतसूर्यग्रहणमिव ग्रहणं नोच्यते। यतो बुधबिम्बं शुक्रबिम्बं वात्यल्पमितं न तेन सूर्याच्छादनं संभवम्। अत एव सूर्यमण्डले केवलं सूर्यव्यासस्य भागव्यासमितमेकं श्यामलं बिम्बं तीव्रगत्या चलद्दृश्यते। आच्छादनम् चन्द्रः पूर्वदिशां भ्रमन् प्रायेण देदीप्यमाननक्षत्राणां पुरः आगच्छति। नक्षत्रं च आच्छादयति। एवं भूतो नक्षत्रलोप आच्छादनं कथ्यते। नॉटिकल पंचांगे मुख्यानां आच्छादनानां गणनादयः पूर्वे दृष्टा भवन्ति। सूर्यग्रहणवत् सर्वत्राच्छादनानि न दृश्यन्ते। विभिन्नस्थानेषु च विभिन्नकालेषु दृश्यन्ते। ज्योतिर्गणिते आच्छादनानि परममहत्त्वपूर्णानि। आच्छादनानां वेधैः चन्द्रस्य विषुवांशा रेखांशाश्च पार्थिवरेखांशाः चन्द्रस्य कक्षावृत्तं सूर्यलम्बनं नक्षत्राणां ग्रहाणाञ्च बिम्बव्यासाश्च सूक्ष्मातिसूक्ष्मं निर्णीयन्ते। बुधशुक्रयोः संक्रमणानि। ग्रहणवत् विद्यते एकोन्यो दृग्विषयः। साधारणतो लघुग्रहौ बुधशुक्रौ सूर्यबिम्बस्य उपर्यधो वा कक्षायां भ्रमतः। कक्षाणमनत्वात् परन्तु यदि पृथिवीतयोः क्रांतिसंपाते विद्यते तर्हि तौ सूर्यबिम्बस्य संक्रमणं कुर्वन्तौ अवलोक्येत। अर्थात् तौ बिन्दुरूपेण गच्छन्तौ दृश्येते। इदं चन्द्रकृतसूर्यग्रहणमिव ग्रहणं नोच्यते। यतो बुधबिम्बं वात्यल्पमितं न तेन सूर्याच्छादनं संभवम्। अत एव सूर्यमण्डले केवलं सूर्यव्यासस्य भागव्यासमितमेकं श्यामवर्णं बिम्बं तीव्रगत्या चलद्दृश्यते। पृथिवी बुधस्य क्रांतिसमवर्ति मध्यतो मई मासस्य सप्तमे दिनांके नवंबर मासस्य नवमे दिनांके च गच्छति। अत एव यदि लघुयुतिः पञ्चमैतः एकादशमै पर्यन्तं पञ्च नवंबरतः पञ्चदश नवंबर पर्यन्तं वा भवति तर्हि संक्रमणानि दृश्यन्ते। एकस्मिन् ख्रिस्तीयशतके प्रायेण त्रयोदश संख्याकानि संक्रमणानि लभ्यन्ते। बुधसंक्रमणानि दूरदर्शकं विना दृष्टिपथं नावतरन्ति। अधो बुधसंक्रमणानां दिनाङ्क दीयन्ते। दिनाङ्कः मासः ख्रिस्ताब्दः इति अस्यां सरण्यां विद्यन्ते। अस्य अध्ययनेन भवान् तज्ज्ञातुं प्रभविष्यति। इदानीम् अधुना फलितस्कन्धे बहुविधाः बुधस्य चर्चा आयाति। तस्य किञ्चित् पठनम् अत्र प्रदत्तम्। बुधः शुक्रौ सूर्यस्य आसन्नवर्तिनौ ग्रहौ स्तः। यौ सर्वदा सूर्यस्यानुचाराविवाग्रतः पृष्ठतश्च गच्छन्तौ सूर्यसान्निध्यादाकाशे प्रातः सायङ्कालयोः आसन्न एव प्रागाकाशं सूर्योदयकालात्
पूर्वं पश्चिमं च सूर्यास्तानन्तरं दृश्यते। तत्र मध्यमापेक्षया स्पष्टग्रहस्य शीघ्रोच्चपादयोः आकर्षणे ग्रहस्य क्रांतिवृत्तात् शरतुल्यांतरस्य ज्ञाने ग्रहस्थानात् षड्भाधिकांतरितः प्रथमपातः ग्रहं स्वस्थानीय क्रांत्यंतात् उत्तराभिमुखं शरतुल्यं ग्रहस्थानात् प्रथमराशिषट्के स्थितश्च पातः ग्रहं स्वस्थानीय क्रांत्यंतात् दक्षिणाभिमुखं शरतुल्यं प्रचालयति। परंतु बुधशुक्रयोः प्रसंगे ये पातभगणाः सिद्धांतग्रंथेषु पठिताः सन्ति ते शीघ्रकेन्द्रभगणैर्युक्ताः सन्ति, यथा भास्करः ये चात्र पातभगणाः पठिताज्ञभृग्वो ते शीघ्रकेन्द्रभगणैरधिका यतस्युः। अत एव पातशीघ्रोच्चयोः षड्राश्यल्पेऽन्तरे ग्रहाणां याम्याकर्षणं षड्भाधिके चान्तरे सौम्याकर्षणं सिध्यति। यथोक्तं सूर्यसिद्धान्ते बुधभार्गवयोः शीघ्रात् तद्वत् पातो यदा स्थितः तच्छीघ्राकर्षणात् तौ तु विक्षेप्येते यथोक्तवत्। अयं सूर्यं परितः अष्टाशीतिदिनेषु परिभ्रमति। दीर्घवृत्ताकारकक्षाया मध्यमकर्णः 5, 7, 9, 0, 9, 1, 0, 0 किलोमीटर, भूमध्यरेखीयव्यासमानं 4, 8, 8, 0 किलोमीटर, अक्षोपरि परिभ्रमणकालः 61 दिनानि सिध्यति। अस्य दीर्घवृत्तस्योत्केन्द्रिता 0.206 मिता, युतिकालश्च 1.16 दिनानि, कक्षायावेगः 23 क्रोशार्धानि प्रति सेकेण्ड मितमस्ति। बुधे वायुमण्डलं नास्ति। अस्य पृष्ठीयं तापमानं 400 डिग्री सेंटिग्रेड मितं, घनत्वं 0.98, गुरुत्वाकर्षणं च 0.38 मितमस्ति। बुधस्य फलं भारतीय ज्योतिषशास्त्राधारेण फलनिर्धारणक्रमे बुधस्य क्षेत्रे लोहित्यो नदः, सिन्धुनदः, सरयू, गांभीरिका, रथाख्या च नद्यः, गंगा, कौशिकी, सरस्वती, चंद्रभागादि नद्यः। मथुरायाः पूर्वार्धे हिमवत् पर्वते गोमंत चित्रकूट पर्वतयोः स्थिता जनाः सौराष्ट्रजनाः सेतुगामिनः जलमार्गेण गमनशीलाः पण्यवृत्तयः बलनिवासिनः बिलनिवासिनः पर्वतनिवासिनः वापी कूप तडागादयः यंत्रज्ञाः गेयज्ञाः लेखकाः मणिलक्षणज्ञाः रागयुक्तविदः गंधयुक्तज्ञाः चंद्रकर्मज्ञाः चित्रकर्मज्ञाः वैयाकरणाः गणितज्ञाः एषां प्रसाधकनिरताः। रसायन वाजीकरणादि ज्ञानसंपन्नाः शिल्पज्ञाः तक्षकाः लेखक लेपकर कुंभकाराः अयस्कार कर्मविदः गूढार्थवेदिनः प्रसेनादि दर्शनेन जीविताः तालः कवयः शठाः पिशुनः वश्योच्चाटन विद्वेषण मारणादि कर्मरताः दूताः क्लीबाः उपहासकुशलाः तंत्रज्ञाः इंद्रजालज्ञाः रक्षाधिकृतः नटाः नर्तकाः घृतं तैलं स्नेह बीजानि निम्बादयः तिक्तपदार्थाः ब्रह्मचारी प्रभृतयः जनाः रसायनज्ञाने निपुणाः वेसराः अश्वविशेषा बुधस्य अधिकारक्षेत्रे समायान्ति। आकाशेयं हेमकांति सदृशः शुक्रवर्णः शस्यकमणि सदृशः नीलवर्णः लघुः स्निग्धमूर्तिः यदा दृश्यते तदा लोके शुभाय अन्यथा भयाय भवति। स्वोदयकाले कदाचिदपि अयम् उत्पातरहितो न भवति। यथोक्तं बृहत्संहितायां बुधाचारे नोत्पात परित्यक्तः कदाचिदपि चंद्रजो व्रजत्युदयम् जल दहन पवन भयकृत् धान्यार्धक्षय
विवृद्धौ वा स्वातंत्रेण सौम्यग्रह मिथुन कन्या राशयो रधिपतिर बुधः शुभग्रहाणां संबंधेन शुभः पापग्रहाणां संबंधेन च पापो भवति अन्यच्च सर्वमेतद् विषयकं वैशिष्ट्यं निम्नलिखित सारणी द्वारा ज्ञातव्यम् स्पष्टार्थमिदं चक्रं प्रदत्तमस्ति अस्य चक्रस्य अध्ययनं नितराम् आवश्यकम् पुनश्च बुधस्य विषये एतत् यत् पठितं सरण्यां तद्वारा आकृत्यायं मध्यमस्वरूपः प्रियवादी दूर्वाश्यामवर्णः विस्तृतस्नायुयुक्तः सर्वेष्वपि कार्येषु दक्षः दृढत्वकः कफवातपित्तमिश्रितप्रकृतिकः नित्यं प्रसन्नचित्तश्च भवति यथोक्तं वराहमिहिरेण लघुजातके मध्यमरूपः प्रियवाग् दूर्वाश्यामः शिरातो निपुणः त्वक्सारस्त्रिस्थूणः सततं हृष्टस्तु चन्द्रसुतः अशुभस्थानेषु स्थितिवशादयं गुह्यरोगेण उदररोगेण गुप्तांगजन्यरोगेण वायुरोगेण कुष्ठरोगेण मन्दाग्निना शूलरोगेण संग्रहणीरोगेण तथा च मनीषिभिः वैष्णवतपस्विभिः प्रेतैश्चातीव दुःखं ददाति यथोक्तं गुह्योदरादृश्यसमीरकुष्ठमन्दाग्निशूलग्रहणीरुगाद्यैः बुधादिविष्णुप्रियदासभूतैरतीव दुःखं शशिजः करोति विशेषतयानेन विद्याबन्धुविवेकमातुलसुहृत्त्वक्कर्मकृद्बोधनः इत्यादिना विद्यायाः बन्धूनां विवेकस्य मातुलस्य मित्राणां सुहृदां त्वचः कर्मकर्तृणाञ्च विचारः क्रियते सारांशिका अस्य पाठस्य अध्ययनेन किं किम् अभिज्ञातम् इति विषये सूर्यं विहाय सर्वे ग्रहाः स्वस्वकक्षावृत्ते भ्रमन्ति सूर्यस्तु क्रान्तिवृत्ते भ्रमति बुधस्य स्वरूपादिज्ञानम् अध्यायेऽस्मिन् सम्यक्तया प्रतिपादितं वर्तते बुधस्य परमशरज्ञानं सारल्येन आयाति बुधमण्डले संक्रमणानि कथं जायन्ते एतस्यापि विषयाः अध्यायेऽस्मिन् प्रतिपादिताः वर्तन्ते बुधमण्डले वायुमण्डलस्याभावः वर्तते बुधस्य तापक्रमः अत्यधिकः सूर्यसामीप्यत्वात् बुधस्य वास्तविकव्यासः 3.19 डिग्री क्रोशार्धमितं वर्तते युतिकालः 1.10 दिनानि लघुयुतिकालः 20 दिनानि परमेणान्तरं 33 दिनानि लभ्यन्ते इदानीं विश्वासः अस्ति यत् अस्य पाठस्य अध्ययनेन भवान् सम्यक्तया बुधग्रहस्य स्वरूपविषये तस्य स्थितिप्रकृतिविषये तस्य अवस्थानां विषये च सम्यक् ज्ञातवान् इति शुभाशयः